श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 30 सर्गः। ततस्तमक्षोभ्यबलं लङ्काधिपतये चराः सुवेले राघवं शैले निविष्टं प्रत्यवेदयन् चाराणां रावणः श्रुत्वा प्राप्तं रामं महाबलं जातोद्वेगोऽभवत् किञ्चित् शार्दूलं वाक्यमब्रवीत् अयथावच्यते वर्णः दीनश्चासि निशाचरा नासि कच्चिदमित्राणां क्रुद्धानां वशमागतः इति तेनानुशिष्टस्तु वाचं मन्दमुदीरयत् तदा राक्षसशार्दूलं शार्दूलो भयविह्वलः न ते चारयितुं शक्या राजन् वानरपुङ्गवाः विक्रान्ता बलवन्तश्च राघवेण च रक्षिताः नापि सम्भाषितुं शक्याः सम्प्रश्नोऽत्र न लभ्यते सर्वतो रक्ष्यते पन्थाः वानरैः पर्वतोपमैः प्रविष्टमात्रे ज्ञातोऽहं बले तस्मिन्न चारिते बलात् गृहीतो रक्षोभिः बहुधास्मि विचालितः जानुभिः मुष्टिभिः दन्तैः तलैश्चाभिहतो भृशम् परिणीतोऽस्मि हरिभिः बलवद्भिः अमर्षणैः परिणीय च सर्वत्र नीतोऽहं रामसंसदम् रुधिरादिग्धसर्वाङ्गः विह्वलश्चलितेन्द्रियः हरिभिः वध्यमानश्च याचमानः कृताञ्जलिः राघवेण परित्रातः जीवामीति यदृच्छया येष शैलैः शिलाभिश्च पूरयित्वा महार्णवं द्वारम् आश्रित्य लङ्कायाः रामः तिष्ठति सायुधः गरुडौ व्यूहमास्थाय सर्वतो हरिभिर्वृतः मां विसृज्य महातेजाः लङ्कामेवाभिवर्तते पुरा प्राकारमायाति क्षिप्रं एकतरं कुरु सीतां वास्मै प्रयच्छासु सुयुद्धं वा प्रदीयताम् मनसा तं तदा प्रेक्ष्य तच्छ्रुत्वा राक्षसाधिपः शार्दूलं सुमहद्वाक्यम् अथोवाच स रावणः यदि मां प्रतियुध्येरन् देवगन्धर्वदानवाः नैव सीतां प्रदास्यामि सर्वलोकभयादपि एवमुक्त्वा महातेजाः
रावणः पुनरब्रवीत् चारिता भवता सेना केऽत्र शूराः प्लवङ्गमाः कीदृशाः किं प्रभाः सौम्य वानराये दुरासदाः कस्य पुत्राश्च पौत्राश्च तत्त्वमाख्याहि राक्षसा तथाऽत्र प्रतिपत्स्यामि ज्ञात्वा तेषां बलाबलम् अवश्यं बलसङ्ख्यानं कर्तव्यं युद्धमिच्छताम् तथैव मुक्तः शार्दूलः रावणेनोत्तमश्चरः इदं वचनमारेभे वक्तुं रावणसन्निधौ अदर्शरजसः पुत्रः युधिराजा सुदुर्जयः गद्गदस्याथ पुत्रोऽसौ जाम्बवानिति विश्रुतः गद्गदस्यैव पुत्रोऽन्यः गुरुपुत्रः शतक्रतोः कदनं यस्य पुत्रेण कृतं एकेन रक्षसाम् सुषेणश्चापि धर्मात्मा पुत्रो धर्मस्य वीर्यवान् सौम्यः सोमात्मजश्चात्र राजन् दधिमुखः कपिः सुमुखो दुर्मुखश्चात्र वेगदर्शी च वानरः मृत्युर्वानररूपेण नूनं सृष्टः स्वयंभुवा पुत्रो हुतवः स्याथ नीलः सेनापतिः स्वयम् अनिलस्य च पुत्रोऽत्र हनूमानिति विश्रुतः नप्ताशक्रस्य दुर्धर्षः बलवान् अंगदो युवा मैन्दश्च द्विविधश्चोभौ बलिनावस्वि सम्भवौ पुत्रा वैवस्वतस्यात्र पञ्चकालान्तकोपमाः गजो गवाक्षो गवयः शरभो गन्धमादनः दशवानरकोट्यश्च शूराणां युद्धकाङ्क्षिणां श्रीमतां देवपुत्राणां शेषं नाख्यातुमुत्सहे पुत्रो दशरथस्यैषः सिंहसंहननो युवा दूषणो निहतो येन खरश्च त्रिशिरास्तथा नास्ति रामस्य सदृशः विक्रमे भुवि कश्चन विराधो निहतो येन कबन्धश्चान्तकोपमः वक्तुं न शक्तो रामस्य नरः कश्चिद्गुणान्क्षितौ जनस्थानगता येन यावन्तो राक्षसाः हताः लक्ष्मणश्चात्र धर्मात्मा मातङ्गानामिवर्षभः यस्य बाणपथं प्राप्य न जीवेदपि वासवः श्वेतो ज्योतिर्मुखश्चात्र भास्करस्यात्मसम्भवौ वरुणस्य च पुत्रोऽन्यः हेमकूटः प्लवङ्गमः विश्वकर्मसुतो वीरः नलः प्लवगसत्तमः विक्रान्तो बलवानत्र
वसुपुत्रः सुदुर्धरः राक्षसानां वरिष्ठश्च तव भ्राता विभीषणः परिगृह्य पुरीं लङ्कां राघवस्य हिते रतः इति सर्वं समाख्यातं तवेदं वानरं बलं सुवेलेऽधिष्ठितं शैले शेषकार्ये भवान् गतिः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 30 सर्गः।